प्रातरग्निम् प्रातरिन्द्रम् हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगम् पूषणम् ब्रह्मणस्पतिम् प्रातः सोममुत रुद्रम् हुवेम ॐ प्रातर्जितम् भगमुग्रम् हुवेम वयम् पुत्रमदितेर्यो विधर्ता आद्रश्चिद्यम् मन्यमानस्तुरश्चिद्राजा चिद्यम् भगम् भक्षित्याह ॐ भगप्रणीतर्भग सत्यराधो भगीमाम् धियमुदवाददन्नः भगप्रणो जनय गोभिरश्वैर्भगप्रन्रिभिन्रिवन्तः स्याम ॐ उतेदानीम् भगवन्तः श्यामोत प्रपित्वा उत मध्ये अर्णाम् उतोदितामघवन् सूर्यस्य वयम् देवानाम् सुमतौ स्याम ॐ भग एव भगवामस्तु देवास्तेन वयम् भगवन्तः स्याम तन्त्वा भग सर्वयुज्यो हवेति स नो भग पुरयेता भवेह।